अर्जुन उवाच पश्यामि देवांस्तव देवदेहे सर्वांस्तथाभूतविशेषसङ्घान् ब्रह्माणमीशम् कमलासनस्थम् ऋषींश्च सर्वानुरगांश्च दिव्यान् अर्जुनः उवाच पश्यामि देवान् तव देव देहे सर्वान् तथा भूत विशेष संखान ब्रह्माणं ईशं कमल आसनस्थं ऋषि च सर्वान् उरगान च अर्जुन उवाच अर्जुन उवाच पश्या देवां स्तव देदेह पशा देवा सर्वां स्थता भूत विशेष स ब्रह्माणमीषं कमलासनस्थम् ब्रह्माणमीशं कमलासनस्थम् ऋषींश्च सर्वानुरगांश्च दिव्यान् ऋषींश्च सर्वानुरगांश्च दिव्यान् पश्यामि देवांस्तव देव सर्वांस्तथा भूतविशेषसङ्घान् पश्यामि देव ब्रह्माणमीशं कमलासनस्थमृषींश्च सर्वानुरगांश्च दिव्यान् ब्रह्माणमीशं कमलासनस्थं ऋषीश्च सर्वानुरगांश्च दिव्यान् पश्यामि देवांस्तव देव देहे सर्वांस्तथा भूतविशेषसङ्घान् ब्रह्माणमीशं कमलासनस्थ ऋषींश्च सर्वानुरगांश्च दिव्यान् पश्यामि देवांस्तव देवदेहे सर्वांस्तथाभूतविशेषसङ्घान् ब्रह्माणमीशं कमलासनस्थं मृषींश्च सर्वानुरगांश्च दिव्या